ఓం శ్రీమాత్రే నమః. మూక పంచశతిలోని ఆర్యాశతకంలోని శ్లోకాలు. కారణపరచిద్రూపా కాంచీపుర సీమ్ని కామపీఠగతా కాచన విహరతి కరుణా కాశ్మీరస్తబక కోమలాంగలతా కంచన కాంచీతిలకం करधृत कोदण्डबाण शृणिपाशं कठिनस्तनभरनम्रं कैवल्यानन्दकन्दमवलम्बे चिन्तितफलपरिपोषण चिन्तामणिरेव काञ्चिनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित् सुखादारा कुटिलकचं कठिनकुचं कुन्दस्मितकान्तिकुङ्कुमच्छायं कुरुते विहृतिं काञ्च्यां कुलपर्वत सार्वभौम सर्वस्वं पञ्चशरशास्त्रबोधना परमाचार्येण दृष्टिपातेन काञ्चीसीम्नि कुमारी काचन मोहयति कामजेतारं परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रावयवनया पङ्कजसब्रह्मचारि लोचनया ऐश्वर्यमिन्दुमौलेः ऐकात्म्य प्रकृतिकाञ्चिमध्यगतम् ऐन्दव किशोरशेखरम् ऐदं पर्यञ्चकास्ति निगमानां श्रितकम्पासीमानं शिथिलितपरशिवधैर्यमहिमानं कलये पाटलिमानं कंचन किंचुकित भुवन भूमानम् आदृत कांची निलयाम् आद्यामारूढ यौवनोटोपाम् आगमवतं सकलिकाम् आनन्दाद्वैत कंदलिं वन्दे तुंगाभिराम कुचभर शृङ्गारितमाश्रयामि काञ्चिगतं गंगाधर परतन्त्रं शृङ्गाराद्वैततन्त्र सिद्धान्तम्।